श्री विष्णु सहस्रनामावली। ओम सच्चिदानंद स्वरूप। विश्वं विष्णु विषटकार भुव भव्य भवत प्रभु सूतकृत भूतभृत भाव भूतात्मा भूतभावन पूतात्मा परमात्मा मुक्तानां परमागति अव्यय पुरुष साक्षी क्षेत्रज्ञ अक्षर योग योगविदाम नेता प्रधान पुरुषेश्वर नारसिंह वपु श्रीमान केशव पुरुषोत्तम सर्व शर्व शिव स्थाणु भूतादि निधिर्व्यय संभव भावन भर्ता प्रभव प्रभु ईश्वर स्वयंभू शंभु आदित्य पुष्कराक्ष महास्वनः अनादि निधन धाता विधाता धातुरोत्तम अप्रमेय ऋषिकेश पद्मनाभ अमर प्रभु विश्वकर्मा मनु त्वष्टा स्थविष्ठ स्थविरो ध्रुव आग्रह शाश्वत कृष्ण लोहिताक्ष प्रतर्दन प्रभूत त्रिकुब्धाम पवित्रम मंगलम परम ईशान प्राणदा प्राण ज्येष्ठ श्रेष्ठ प्रजापति हिरण्यगर्भ भूगर्भ माधव मधुसूदन ईश्वर विक्रमी धन्वी मेधावी विक्रम क्रमः अनुत्तमः दुराधर्ष कृतिग कृति आत्मवान सुरेश शरणम शर्म विश्वरेता प्रभा प्रजाभव अह संवत्सर व्याल प्रत्यय सर्वदर्शन अज सर्वेश्वर सिद्ध सिद्धि सर्वादि अच्युत वृषाकपि अमेयात्मा सर्वयोग विनिसृत वसु वसुमना सत्य समात्मा असम्मित सम अमोघ पुंडरीकाक्ष वृषकर्मा वृषाकृति रुद्र बहुशिरा बभ्रु विश्वयोनि शुचिश्रवा अमृत शाश्वत स्थाणु वरारोह महातपा सर्वग सर्विद्भानु विश्वक्सेन जनार्दन वेद वेदविद अव्यंग वेदांग वेदविद कवि लोकाध्यक्ष सुराध्यक्ष धर्माध्यक्ष कृताकृत चतुरात्मा चतुर्व्यूह चतुर्दृष्ट चतुर्भुज भ्राजिष्णु भोजनम भोक्ता सहिष्णु जगदादिज अनग विजय जेता विश्वयोनि पुनर्वसु उपेंद्र वामन प्रांशु अमोघ शुचि ऊर्जित अतेन्द्रिय संग्रह सर्ग घृतात्मा नियम यम वेद वैद्य सदा योगी वीरहा माधव मधु अतीन्द्रिय महामाय महोत्साह महाबल महाबुद्धि महावीर महाशक्ति महाद्युति अनिर्देशवपु श्रीमान अमेयात्मा महादृधिक महिश्वास महिभर्ता श्रीनिवास सतांगति अनिरुद्ध सुरानंद गोविंद गोविंदपति मरीच दमन हंस सुपर्ण भुजगोत्तम हिरण्यनाभ सुतपा पद्मनाभ प्रजापति अमृत्यु सर्वदक सिंह संधाता संधिमान स्थिर अज दुर्मर्षण शास्ता विश्रुतात्मा सुरारिहा गुरु गुरोत्तम धाम सत्य सत्य पराक्रम निमिष अनिमिष श्राग्वी वाचस्पतिरुदारधि अग्रणी ग्रामणी श्रीमान न्याय नेता समीरण सहस्त्रमूर्ता विश्वात्मा सहस्त्रताक्ष सहस्त्रपात आवर्तन निवृत्तात्मा समृद्ध संप्रमर्दन असंवत्सर वहनी अनिल धरणीधर सुप्रसाद प्रसन्नात्मा विश्वधिक विश्वभुक विभु सत्कर्ता सत्कृत साधु जीव्यु नारायण नर असंख्य अप्रयात्मा विशिष्ट शिष्टकृत शुचि सिद्धार्थ सिद्ध संकल्प सिद्धता सिद्ध साहन सिद्ध साधन वृषाही। वृषभ, विष्णु, विश्वपर्वा, वृषोदर, वर्धन, वर्धमान, विविक, श्रुतिसागर, सुभुज, दुर्धर, वाग्मी, महेंद्र, वसुद, वसु, नैकरूप, बृहद्रिप, शिवपिष्ट, प्रकाशन, ओजस, तेजो, धृतिधर, काशात्मा, प्रतापन, रिद्ध, स्पष्टाक्षर, मंत्र, चंद्राशु, भास्कर, द्युति, अमृतांशुद्भव, भानु, शशि बिंदु, सुरेश्वर, औषधम, जगता सेतु, सत धर्म पराक्रम, भूत भव्य भवननाथ, पवन पावन, अनल कामहा, कामकृत कांत काम, कामप्रत प्रभु, युगाधिकृत युगावर्त, नैकमाय महाशन, अदृश्य व्यक्त रूप, सहस्रजित अनंतजित, इष्ट अविशिष्ट शिष्ट शिष्टेष्ट, शिखंडी, नहुष, वृष, क्रोधा, क्रोधकृत कर्ता, विश्वबाहु, महिधर, अच्युत, प्रथित, प्राण, प्राणदा, वासवानुज, अपानिध, अधिष्ठिनम, अप्रमत्त, प्रतिष्ठित, स्कंद, स्कंदधर, धुर, वरद, वायुवाहन, वायुदेव, बृहद भानु, आदिदेव, पुरंदर, अशोक, तारण, तार, शूर, शौरी, जनेश्वर, अनुकूल, शतावर्त, पद्मी, पद्मनिभेक्षण, पद्मनाभ, अरविंदाक्ष, पद्मगर्भ, शरीरभृत, महारिद्धि, रिद्ध, वृद्धात्मा, महाक्ष, गरुणध्वज, अतुल, शरभ, भीम, सम्यक, हरवीर हरि, सर्वलक्षण, लक्षण, लक्ष्मीवान, समितिंजय, विक्षर, रोहित, मार्ग, हेतु, दामोदर, स, महिधर, महाभाग, वेगवान, अमिताशन, उद्भव, देव, श्रीगर, परमेश्वर, करणम, कारणम, कर्ता, विकर्ता, गहन, गु, व्यवसाय, व्यवस्थान, संस्थान, स्थानद, ध्रुव, परिधि, परम स्पष्ट, तुष्ट, पुष्ट, सुभेक्षण, राम, विराम, विरत, मार्ग, नी, नय, जय, अनय, वीर, शक्तिमताम, श्रेष्ठ, धर्म, धर्म विद्युतम, वैकुंठ, पुरुष, प्राण, प्राणद, प्रणव, पृथु, हिरण्यगर्भ, शत्रुघ्न, व्याप्त, वायु, अधोक्षज, ऋतु, सुदर्शन, काल, परमेष्टि, परिग्रह, उग्र, संवत्सर, दक्ष, विश्राम, विश्व, दक्षिण, विस्तार, विस्तारकर्ता, स्थावर, स्थाणु, प्रमाणम, बीजम, व्यम, अर्थ, अनर्थ, महाकोश, महाभोग, महाधन, अनिर्विश्व, स्थविष्ट, अभूधर्मयूप, महामक, नक्षत्र नेमी, नक्षत्री, छम, छान, समीहन, यज्ञ, इंज, महेंज, ऋतु, कृतु, सत्रम, सतांगति, सर्वदर्शी, विमुक्तात्मा, सर्वज्ञ, ज्ञान, मुक्तमम, सुव्रत, सुमुख, सूक्ष्म, सुघोष, सुखद, सुहृद, मनोहर, जितक्रोध, वीरबाहु, विदारण, स्वापन, स्ववश, व्यापी, नैकात्मा, नैक, कर्म, कृत, वत्सर, वत्सल, वत्सी, रत्नगर्भ, धनेश्वर, धर्मगुरुप, धर्मकृत, धर्मी, सत्य, असत, शरणम, अक्षरम, अविज्ञात, सहस्रांशु, विधाता, कृत लक्षण, गभस्थ नेमी, सत्वस्त, सिंह, भूत, महेश्वर, आदिदेव, महादेव, देवेश, देव, बृहद्गुरु, उत्तर, गोपति, गोप्ता, ज्ञानगम, पुरातन, शरी, भूवृत, भोक्ता, कपींद्र, भूरिदक्षिण, सोमप, अमृतप, सोम, पुरजित, पुरुषोत्तम, विनय, जय, सत्संग, दशहार, सततांगपति, जीव, विनीत, साक्षी, मुकुंद, अमित, विक्र, अम्बोनिधि, अनंतक, अनंतात्मा, महोदधीश, अज, महाहम, स्वभाव, जितामित्र, प्रमोदन, आनंद, नंदन, नंद, सतधर्मा, त्रिविक्रम, महर्षि, कृतिक, मेदिनीपति, त्रिपद, त्रिदाशक्ष, महाशृंग, कृतांतकृत, महावराह, गोविंद, सुषेण, कंकांगति, गुह, गंभीर, गहन, गुप्त, चक्र, गदाधर, वेदा, स्वांग, अजित, कृष्ण, दृढ़, संकोर्षित, वरुण, वारुण, वृक्ष, पुष्कराक्ष, महामना, भगवान, भगहा, आनंदी, वनमाली, हलायुध, आदित्य, ज्योतिरादित्य, सहिष्णु, गति, सत्तम, सुधन्वा, खंड, परशु, दारुण, द्रविड़प्रद, दिविस्पृक, सर्व, दृग्व्यास, वाचस्पतिर्योनिज, त्रिसामा, सामक, साम, निर्वाणम, भेषजम, भिषक, संन्यासकृत, शम, शांत, निष्ठा, शांत, परायण, शुभांग, शांति, श्रेष्ठा, कुमुद, कुवलेश, गोहित, गोपति, गोप्ता, वृषभाक्ष, विषप्रिय, अनिर्वर्ती, निवृत्तात्मा, संक्षेपता, क्षेमकृत, शिव, शिवस्वक्ष, शिवा शिपति शिवितान्वर श्रीधर शीशा श्रीनिवास श्रीनिधि शिवमानवन श्रीकर श्रीधर श्रेय श्रीमान लोकत्राशय स्वच्छ स्वडंग शतानंद नंदी ज्योतिर्गणेश्वर विजितात्मा अवेद्यात्मा सत्कीर्ति चित्र संशय उदीर्ण सर्वतश्चक्षु आशीष शाश्वत स्थिर भूषण भूषण भूति विशोक शोकनाशन अर्चित मान अर्चित कुंभ विशुद्धात्मा विशोधन अनिरुद्ध अप्रतिरथ प्रद्युम्न अमित विक्रम कालनेमि निहा वीर शौरी शूरजनेश्वर त्रिलोकात्मा त्रिलोकेश केशव केशिया हरि कामदेव कामपाल कामी कांत कृतागम अनिर्देशपि विष्णु वीर अनंत धनंजय ब्रह्मण्य ब्रह्मकृत ब्रह्मा ब्रह्म ब्रह्मविवर्धन ब्रह्मविद ब्रह्मण ब्रह्मी ब्रह्मज्ञ ब्रह्मण प्रिय महाकर्म महाकर्मा महातेजा महोरग महाकृतु महायज्वा महायज्ञ महावि स्तव्य स्तवप्रिय स्तोतम स्तुति स्तोता रणप्रिय पूर्ण पुरायता पुण्य पुनकीर्ति अनामय मनोजव तीर्थंकर वसुरेता वसुप्रद वसुप्रदा वसुदेव वसु वसुमना हवि सद्गति सत्कृति सत्ता सद्भूति सत्परायण शूरसेन यदुश्रेष्ठ सन्निवास सुयामुन सूतवास वासुदेव सर्वा सुनीलय अनिल दर्पहा दर्पद दृप्त दुर्धर अपराजित विश्वमूर्ति महामूर्ति दीप्तमूर्ति मूर्तिमान अनेक मूर्ति अव्यक्त शतमूर्ति शतानन एक नैक सब कहा किम यत तत् पद्मनोत्तम लोकबंधु लोकनाथ बांधव भक्तवत्सल सुवर्णवर्ण हिमांग वरांग चंदागदी वीरहा विषम शून्य घृताशी अचल चल अमानी मानद मान लोकस्वामी त्रिलोकदृक् सुमेधा मेधज धन सतमेध धराधर तेजोवृष धृतिधर प्रग्रह सर्वशास्त्र भूतान्वर निग्रह व्यग्र नेक्षिंग गदागज चतुर्मूर्ति चतुर्बाहु चतुर्व्यूह चतुर्गति चतुरात्मा चतुर्भाव चतुर्वेदविद एकपाद समावर्त निवृत्तात्मा दुर्जय दुरतिकम दुर्लभ दुर्गम दुर्ग दुरावास दुरारिया भूभांग लोकसारंग सतंतु तंतुवर्धन इंद्रकर्मा महाकर्मा कृतकर्मा कृतागम उद्भव सुंदर सुंद रत्नाप सुलोचना अर्क वात्सन श्रृंगी जयंत सर्वविजयी सुवर्ण बिंदु अक्षोभ्य सर्ववागीश्वरेश्वर महाहृद महागर्त महाभूत महानिधि कुमुद कुंदर कुंद परजन पावन अनिल अमृतास अमृतवपु सर्वज्ञ सर्वतोमुख सुलभ सुव्रत सिद्ध शत्रुजित शत्रुतापन निग्रोध उदुम्बर अश्वत्थ चारु रांद्र निशूधन सहस्त्रर्चि सप्तजीवा सप्तौदा सप्तवाहन अमूर्ति अनघ अचिंत भयकृत भयनाशन अणु बृहत कृष्ण स्थूल गुणभूत निर्गुण महान अघृत स्वघृत स्वयस प्रागवंश वंशवर्धन भारभृत कथित योगी योगेश सर्वकामत आश्रय श्रवण श्याम सुपर्ण वायुवाहन धनुर्धर धनुर्वेद दंड दमयता दम अपराजिता सर्वस नियंत अनियम अयम सत्वान सात्विक सत सद्धन पराक्रम अभिप्राय प्रयाह अहम प्रियकृत प्रीतिवर्धन विहाय गति ज्योति सुरुचि हुद्बुक विभु रवि विरोचन सूर्य सविता रविलोचन अनंत अंत भोक्ता सुखद नैकज अग्रज अनिर्विश्व लोकधिष्ठानम अद्भुत सनात सनातनतम कपिल कपि अप्य स्वस्तिक स्वस्तिकृत स्वस्ति स्वस्तिमुख स्वस्ति दक्षिण रौद्र कुंडली चक्री विक्रमी ऊर्जित शासन शब्दातिक शपशय शीर्षिर अशवरीकर अक्रूर पेशल दक्ष दक्षिण शमिडानवन वीतभय पुण्य श्रवण कीर्तन उत्तारण दुष्कृतिहा पुण्य दुस्वप्नाशन वीरहा रक्षण संत जीवन परिवस्थित अनंत रूप अनंत श्री जितमन्यु भयापत चतुरक्ष गंभीरात्मा विदिश व्यादिश दिश अनादि भूर्भु लक्ष्मी सुवीर रुचिरांगत जन जमजमादि भीम भीम पराक्रम आधार निलय अधाता पुष्परस प्रजागर उद्भर सत्पथाचार प्रणव पण प्राणद प्राण प्रमाणम प्राणनिलय प्राणभूत प्राणजीवन तत्वम तक्षित। एकात्मा जन्म मृत्युरातिक भूर्भुवस्तरु तार सविता प्रपितामह यज्ञ यज्ञपति यज्ञी यज्ञांग यज्ञवाहन यज्ञभृत यज्ञकृत यज्ञी यज्ञभुक यज्ञसाधन यज्ञांतकृत यज्ञहम अन्नम अन्नाद आत्मयोनि स्वयंजात बैखान सामगायन देवकीनंदन शिष्ट क्षितीश पापनाशन शंभृत नंदकी चंदकी चंदी चक्री शारंगधन्वा गदाधर रथांगपाणी अक्षोभ सर्व प्रणायुत। जय श्री विष्णु भगवान।